अधुना भवत् पितृचरणानाम् अपि च भवत् परिवारस्य परम्परायाः विषये जिज्ञासे. यतोहि अस्मिन् काले सर्वं शास्त्रीयं क्षीयमाणं, सम्प्रदायाः नश्यन्ति, ज्ञानमपि ह्रासं गच्छति. एवम् एतादृशे परिसरे भवत् पितृचरणैः कथम् एतादृशी प्रतिभा सम्पादिता, तस्य शिक्षणं कीदृशमासीत् इति जिज्ञासे. अस्मत् पितृचरणः तत्र नेपालस्य प्रशासनकेन्द्रात् काष्ठमण्डपनगरात् किञ्चित् दूरे पश्चिमदिशि तनहु जनपदे जातः. ते प्रथमम् अस्मत् स्वकीय पितृचरणेभ्यः एव शिक्षां गृहीतवन्तः, प्रारम्भिकीं शिक्षां. तेषां नाम किं? तेषाम् अस्मत् पितामहानां नाम पण्डितकविराजनरनाथशर्मा इति, आचार्यः इति उपनाम वर्तते. अस्माकं कुलं कन्यकुब्जब्राह्मणानां कुलम् अस्ति. माध्यन्दिनीयवायुसेनी शुक्लयजुर्वेदशाखा अस्मदीयशाखा वर्तते, वेदशाखा. तदनुसारं ते पूर्वं व्याकरणं किञ्चित् रघुवंशादिकाव्यं च अधीत्य क्रमशः औपचारिकरूपेण प्रचलित अध्ययनपद्धत्या संस्कृतम् अध्येतुं संलग्नः. तत्र कस्मिन् वयसि? तत्र प्रायः अस्माकं पितामहानाम् एव प्रेरणा आसीत्. तदनन्तरं ते 15 वर्षदेशीयः एव गृहं परित्यज्य विद्यालये सुदूरम् अत्र काष्ठमण्डपनगरम् आगत्य अध्येतुं संलग्नः. तेषां तस्मिन् काले अपि अध्ययनस्य इच्छा तीव्रा आसीत्. ज्ञानदशवर्षाणि यावत् गृहे एव शिक्षणं. तत्र तत्रापि एका पाठशाला आसीत्, भाषापाठशाला इति. तत्र पण्डितः रुद्रशङ्करपौडेलमहाभागः पाठयन्ति स्म. किञ्चित् पठनं विद्यालये, किञ्चित् पठनं स्वगृहे इति कृत्वा 15 वर्षपर्यन्तं ते तत्र पठितवन्तः. तदनन्तरम् अधिकपठनाय काष्ठमण्डपनगरं, या प्राचीना नगरी आसीत्, तत्र संस्कृतपठनपाठनं प्रचलति स्म. तत्र आगत्य क्रमशः प्रथमा, पूर्वमध्यम, उत्तरमध्यमा, शास्त्री, आचार्यः इति परीक्षाः उत्तीर्णः. तदनन्तरं तस्मिन्नेव क्रमे ते तत्र वेदस्य, वेदाङ्गस्य च परिचयं लब्ध्वा तत्र च रुचिं कृतवन्तः. तदनन्तरं तैः वेदवेदाङ्गाध्ययने तस्य अनुशीलने एव स्वजीवनं यापितं. तैः वृत्त्यर्थं विश्वविद्यालये अद्वैतवेदान्तविषयस्य अध्यापनं क्रियते स्म, किन्तु सम्पूर्णवेदवेदाङ्गग्रन्थानाम् अनुशीलने तदध्ययनेन प्राप्तस्य ज्ञानस्य प्रसारे च ते यावज्जीवं संलग्नः जातः. एवञ्च भवत् पित्रोः भ्रातरौ भगिन्यौ वा आसन् ये अपि विद्वांसः? औपचारिकरूपेण तत्र प्रचलितशिक्षापद्धत्यनुसारं तु पठितवन्तः आसन् ते अपि. तत्र वेदवेदाङ्गाध्ययने अस्मत् पितृचरणः एव विशेषता. तत्र कारणं तस्य स्वीया प्रतिभा वा अथवा रुचिः? रुचिः प्रतिभा च द्वयोः मेलनम् अभूत्, अन्यत्र तद् नासीत्. तन्नासीत् रुचिः एतेन कारणेन यत् तत्र ऋषीणां प्रज्ञा कीदृशी इति सदैव चिन्तयन्ति स्म. तत्र शिक्षाशास्त्रेपि भवद्भिः कौण्डिन्येन शिक्षा इति नाम महती शिक्षा रचिता. तत्र सर्वासामपि उपलब्धानाम् अमुद्रितानां च शिक्षाग्रन्थानां परिशीलनं कृत्वा तत्र ग्रन्थरचना अकारि पितृचरणम्.
तत्रापि प्रचलित उच्चारण पद्धतेः संशोधनं तत्रापि वर्तते. संस्कृतस्य यद् उच्चारणम् इदानीं प्रचलितं वर्तते तत्र प्रातिशाख्यानुसारं शिक्षाग्रन्थानुसारं च त्रुटयः का. कृपया कथं शुद्धम् उच्चारणं संस्कृतस्य कार्यम् इति स एव ग्रन्थः तत्र भवतः वाचस्पति तत्र विद्यावारिधितः अपि उपरितनतनः उपाधि वाचस्पति इत्युपाधि वर्तते तस्य कृते स ग्रन्थः सम्पूर्णानन्दसंस्कृतविश्वविद्यालयेन स्वीकृतश्च वर्तते. तत्र यथा अकारस्य उच्चारणं कथं कार्यं, तालव्यसकारस्य उच्चारणं कथं कार्यं, मूर्धन्यषकारस्य उच्चारणं कथं कार्यं, ज य इत्यनयोः संयोजनेन कीदृशम् अक्षरं निष्पद्यते, तस्य उच्चारणं किं, कोषसंयोगे कीदृशम् अक्षरं निष्पद्यते, तस्य उच्चारणं कीदृशम्, इदानीं प्रचलितम् उच्चारणं युक्तं न वा इति, एतेषु केषाञ्चन वर्णानाम् उच्चारणं तत् शुद्धं न दृश्यते शास्त्रानुसारं शिक्षाशास्त्रानुसारम् इति, इत्थं च शुद्धम् उच्चारणं कर्तव्यम् इति तैः तत्र विस्तृतरूपेण निर्दिष्टं वर्तते. यथा माध्यन्तिनेषु अधुना दृश्यते पुरुखः इति वदन्ति, तर्हि तत्र भवत्पितृक्षरणानां विचारः कीदृशः आसीत्? इत्थं तत्र वेदेषु शाखाभेदेन कर्मकाण्डानां भेदः अपि भवति, उच्चारणानामपि भेदः भवति. तस्य निर्धारणं तच्छाखीयशिक्षाग्रन्थे एव भवति तत्प्रमाणं. वेदशाखाविशेषस्य उच्चारणस्य विषये तच्छाखीयग्रन्थस्य प्रामाण्यं तदनुसारं भवति. यथा मूर्धन्यषकारस्य खकाररूपेण उच्चारणं माध्यन्दिनीयशाखायाः ग्रन्थे विहितम्, अतः माध्यन्दिनीयानां कृते तत् शुद्धम्. अन्येषां कृते शिक्षाशास्त्रे नास्ति तर्हि खकारोच्चारणं न भवति. यदा वयं किन्तु लोके वेदलोकसाधारणनियमाः प्रवर्तन्ते, तत्र शाखाविशेषनियमाः न प्रवर्तन्ते लौकिक संस्कृतोच्चारणे. वेदलोकसाधारणशिक्षाशास्त्र सर्व वेद साधारणशिक्षाशास्त्रस्य लोक लौकिक लौकिकोच्चारणस्य कृते ये नियमाः सन्ति ते एव तत्र प्रवर्तन्ते, तस्मात् तदनुसारम् अत्र नेपालदेशे उत्तरभागेपि तत्र लोकभाषायामपि तस्य प्रभावः दृश्यते. षष्ठी इति वदन्ति लौकिकाः जनाः अपि, संस्कृतम् अपठितवन्तः अपि षष्ठी इति न वदन्ति, अपठितः विशेषतः षष्ठी इति वदन्ति. कारणं तु यत्र शुक्लयजुर्वेदीयानां प्रभुत्वं तत्र इति कारणे. वयं तु तत्र वेदे ख इति पुरुषः वदामः, लोके पुरुषः इति वदामः. अस्तु, भवन्तः लोके पुरुषः, लौकिक संस्कृते तु सदैव पुरुषः इत्येव वदामः. भवन्तः वदति अन्य संस्कृत अन्येपि साधारणतया ये तत्र शिक्षाशास्त्रं नाधीतवन्तः ते साधारणतः तत्र दन्त्यसकाररूपेण अपि उच्चारणं कुर्वन्ति, परं ख इति सामान्यतया संस्कृतज्ञः न वदन्ति. अस्तु, लौकिकास्तु तथा खष्टि इत्यादिषु वदन्ति. एवञ्च भवत्पितृक्षरणैः प्रतिपादिते कौण्डिन्यशिक्षानिर्णये लोकात् व्यत्यासः भवता परिगणितः, तत्र तालव्यषकारोऽपि अन्तर्भावितः इति श्रुतं, तत्र को व्यत्यासः इति कृपया उदाहरणरूपेण. शान्तिः इति वक्तव्ये शान्तिः इति दन्त्यसकाररूपेण एव उच्चारणं प्रायः लभ्यते, केचन कुर्युः केचन कुर्वन्ति च, तालव्यसकारस्य उच्चारणे प्रयासं कुर्वन्ति, किन्तु बहुशः जनाः तालव्यसकारमपि दन्त्यसकाररूपेणैव ऊर्ध्वन्यत्वमपि केचन कुर्वन्ति. ऊर्ध्वन्यत्वम् अत्र विशेषः अस्ति इति जानन्ति, परं तत्र तालव्यत्वं किम् इति अज्ञात्वा श्रान्तिः अपि केचन वदन्ति. तन्न यथाशास्त्रं
मूर्धन्यस्य मूर्धन्यरूपेण तालव्यस्य तालव्यरूपेण दन्त्यस्य दन्त्यरूपेण एव कर्तव्यं प्रयत्नेन तत्र शिक्षणीयम् इति अस्माकं संयुक्त कर्षसंयुग्येच्छः इति अस्माकं देशे तु अहं व्याकरणच्छात्रः आसम् पूर्वं कर्षसंयुग्येच्छः इति बहुशः संस्कृतज्ञाः अपि छः इति शिक्षकः एवं वदन्ति केचन तु शिक्षकः शिक्षकः इत्येव वदन्ति अत्यल्पं जनं परं बहुशः शिक्षकः दन्तसकाररूपेण छकाररूपेण शिक्षकः इति एवं वदन्तः सन्ति तन्न शुद्धं तथा न भवितव्यं ज्ञ इति ज्ञ इति केचित् तु तत्र कल्पनया एव तत्र यमवर्णत्वं साधयित्वा सर्वदा एतद् ज्ञ एव भवितव्यम् इत्यपि वदन्ति तदशुद्धं ज्ञ इत्येव इत्यपि निर्णीतम् एवञ्च तत्र तालु मूर्धन्ययोः स्थाने को विचारः कण्ठात् अनन्तरं तालुः वा मूर्धा वा उच्चारणसमये तस्योत्तरं तु वर्णानां क्रमेणैव आगच्छति क ख ग घ ङ च छ ज झ ञ त ठ प्रथमं तालु आगच्छति तथा मूर्धा आगच्छति इति तु वर्णानां क्रमेणैव तस्य उत्तरं दीयते तर्हि क्षवर्गस्य उच्चारणे जिह्वा पृष्ठतः स्पृशेत् एवं न तु लोके यथा अग्रभागं स्पृशेत् लौकिकचकारे तत्र वास्तविकचकारे च तस्य भिन्नता वर्तते तत्र भिन्नता वर्तते तथैव रकारस्य अपि द्विविधम् उच्चारणं रकारस्य र इति तत्र यदि मूर्धास्ताम् अन्यथा तु र इति तत्र शिक्षाशास्त्रे कुत्रचित् मतभेदोऽपि वर्तते वत्सस्थानीयः रकारः मूर्धास्थानीयः रकारः इति स्थानयो सामीप्यं तर्हि तथापि भवितुम् अर्हति तर्हि भवत्पितृक्षणाः अत्यन्तं प्रामाणिकाः इति स्पष्टमेव ज्योतिषशास्त्रे वा अस्तु शिक्षाशास्त्रे वा अस्तु तथा च व्याकरणे अपि भूतसामान्ये लुङेव प्रयोक्तव्यम् स्वभविता वयं तु बाल्ये एव स्वभविता इति वक्तव्यम् इति शिक्षिता एवं व्याकरणे अपि यत् पाणिनिना तत्र उक्तं वर्तते तस्य अनुसरणं कार्यं तस्य प्रामाणिकत्वं स्थापनीयम् इति अस्ति एवं तत्र भवद्भिः निरुक्तस्थानीयं यः एकः महान् कोशः रचितः षट्सहस्रश्लोकात्मकः तत्र निरुक्ते ये शब्दाः सन्ति ते वैदिकशब्दाः तथा च लोके ये शब्दाः सन्ति तेषाम् उभयेषां शब्दानां सम्मेलनेन अमरकोशशैल्या श्लोकबद्धतया अनुष्टुप् श्लोकबद्धतया षट्सहस्रश्लोकात्मकः एकः वेदभाषानिगण्डुः अथवा पाणिनीयकोशः इति नाम कोशः अपि तत्र भवद्भिः रचितः अस्ति सम्पूर्णः अस्ति इदानीं तस्य ब्रह्मवर्गः एव प्रकाशितः ब्रह्मवर्गे वैदिकयज्ञेषु ये शब्दाः आगच्छन्ति ये द्वितीययज्ञेयः शब्दाः सन्ति तेषाम् अर्थसहितं सङ्कलनं श्लोकबद्धतया कृतं तद् सर्वेषु वेदविद्यालयेषु यदि अध्याप्यते तर्हि ते विद्यार्थिनः वैदिकज्ञानेन पूर्णः भविष्यन्ति वैदिकयज्ञसम्बद्धशब्द शब्दानाम् अर्थानाञ्च ज्ञानं तेषां सुकरं भवति इति स तु प्रकाशितः एव वर्तते ब्रह्मवर्गभागः अन्ये भागः प्रकाशिताः न सन्ति ते अपि पश्चात् प्रकाशिताः भविष्यन्ति इति अस्माकं प्रयासः वर्तते एवञ्च तस्य प्रामाणिकविचाराः लोकात् भिन्नाः भवन्ति क्वचित् तर्हि तत्र लोकानां प्रतिक्रिया विरोधपरा आसीत् वा अथवा अनुकूला आसीत् वा विशेषतः ज्योतिषविषये तत्र सामान्यतः वेदाङ्गज्योतिषस्य परिचयाभावात्
तस्य प्रामाणिकत्वस्य परिचयाभावादपि केचन तत्र शङ्किताः भीताः इति मन्यामहे अत्र परिवर्तनं कथं कर्तव्यं तत् साधु न स्यात् सर्वं सर्वत्र भारतवर्षे इत्थमेव क्रियते इति तस्मात् कारणादेव विस्तृता व्याख्या विधिचरणे कृता येन शङ्कायाः अत्र भूमिकायाः विस्तृतता अपि शङ्का निवारणार्थमेव प्रायेण द्विशत पृष्ठानि खलु द्विशतं सार्धद्विशत सार्धद्विशत पृष्ठानि भूमिकया एव तत्र वेद वेदाङ्ग स्मृति पुराण शास्त्रेभ्यः प्रमाणानि संकलितानि सन्ति ते सिद्धान्ताः प्रमाणीकृताः सन्ति साधु साधु एवं यद्यपि केषाञ्चन भीतिरासीत् अन्येपि तुष्टाः प्रोत्साहितवन्तो वा एवम् एवम् अधुना तस्य पञ्चाङ्ग अत्र तिथिपत्रस्य प्रकाशने कारणमेव ओ अन्ये वयमपि एतदनुसारं कर्तुम् इच्छामः इति ते उक्तवन्तः तेनैव कारणेन तेषां प्रेरणया अन्यथा तु स्वप्रयोगार्थमपि तु तत्र पत्रकमेव अनावश्यकम् अन्ये अपि वदन्तः आसन् इति कारणेनैव प्रारम्भो इदानीं तु वयं पृथक्तया तिथिपत्रमपि प्रकाशयितुं वाञ्छामः तत्र अन्ये विषयाः अपि भवेयुः वेदाङ्गज्योतिषोक्ताः विषयाः अपि भवेयुः एवं कृत्वा वयमेव भवतां यादृशं तिथिपत्रम् अस्ति तदनुसारम् अन्यत् वयमपि प्रकाशयितुं वाञ्छामः इति केचन वदन्तः सन्ति कुर्वन्तः तत्र पञ्चाङ्गपत्रनिर्माणमपि कुर्वन्तः अपि सन्ति साधु साधु एवञ्च निघण्टौ वा भवतु शिक्षायां वा भवतु ज्योतिषे वा भवतु व्याकरणेपि किमपि नूतनम् आविष्कृतं वर्तते तत्र मया पूर्वम् उक्तं लकाराणां यथार्थप्रयोगः कर्तव्यः परसवर्ण परसवर्णत्वम् अनुस्वारस्य ययि परसवर्णः एतद् उच्चारणानुकूलम् अस्माकम् उच्चारणप्रक्रियानुकूलम् एतदपि अस्माभिः व्यवहारे केवलम् अनुस्वारस्य प्रयोगः भवति तस्मात् कवर्गीयवर्णे परे ङकारस्य प्रयोगः सुलभः उच्चारणं सुलभं सरलम् एतद् करणीयम् अनुस्वारस्य ययि परसवर्णः इति एवमेव द्वित्तम् अनचि च अचोरहाभ्यां द्वे इति वर्तते अनचि च इति सूत्रेण बहुषु स्थलेषु द्वित्वं भवति तच्च उच्चारणानुकूलं तथा बालकस्य इति कथने बालकस्य एकः सकारः पूर्ववर्ती भवति अन्यः सकारः परवर्ती भवति तत्र द्वौ सकारौ बालकस्य केवलं वेदे केचन मन्यन्ते एतत् वेदे एव एतत् लोके अपि भवति पाणिनि तत्र मुद्रिते पुस्तके तथा अस्ति वेदव्याठनिघण्टुः ब्रह्मवर्गस्य मुद्रणं ब्रह्मवर्गं भवान् तत्र अस्ति वा अस्ति अस्ति तथा कृत्वा प्रदर्शितवन्तः ते यद् उपलब्धं भवति ज्ञानं तत् अन्येभ्यः अपि सुलभं भवेत् इति प्रकाशयितुमपि वाञ्छन्ति स्म तथा प्रकाशितानि उदाहरणानि सन्ति बहूनि परसवर्ण वर्णत्वमपि क्रियते द्वित्वमपि क्रियते तस्मात् तद् व्याकरणस्य तद् अन्विष्य तदानीतम् एवञ्च भवत्पितृक्षणाः ब्रह्म इति वदन्ति वा ब्रह्म इति वदन्ति ब्रह्म अकारः पूर्ववर्ण अकारः एव पूर्ववर्ण तथा च मकारस्य द्वित्वं ब्रह्म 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 तदपि पाणिनीयव्याकरणसम्मतम् ओ बहु प्रामाणिको व्यक्तिः प्रामाणिकी व्यक्तिः अस्ति तत्र षडङ्गस्य अध्ययनं तु पितृचरणैः पूर्वमेव प्रारब्धं तत् प्रथमं शिक्षाशास्त्रे ग्रन्थस्य प्रणयनं कृतम् कौण्डिन्येन शिक्षा इति यस्मिन् अहं जातः अपि नासम् निर्माणप्रारम्भसमये प्रारम्भसमये अहं न जातः आसम् परं तत्र तस्मिन् समये अन्तर्जालोऽपि नासीत् अमुद्रितानि पुस्तकानि न प्राप्यन्ते स्म तत्र बहु परिश्रमं कृत्वा तत्र कल्पना
कल्पना कर्तुं न शक्यते अत्र चेन्नई नगरं तत्र पुणे नगरं गत्वा गत्वा हस्तलिखित ग्रन्थागारं गत्वा शिक्षा शास्त्रं अन्विष्य तस्य सारणं वा प्रतिमुद्रणं वा गृहीत्वा सर्वासाम् उपलब्ध शिक्षाणाम् अध्ययनं कृत्वा निष्कर्ष तैः प्रदत्त अद्भुतम् तत्र उद्धरणमपि कृतम् अत्र इत्थम् अस्ति तेन कारणेन इत्थम् इति वचनानि अपि तत्र उद्धृतानि महाकाय ग्रन्थः व्याकरणे अपि सम्पूर्ण अष्टाध्यायी वार्तिकसहिता अत्र यत्किमपि महाभाष्यादपि अत्यावश्यकं तत्सर्वम् उद्धृत्य प्रतिसंस्कृत्य लिखित्वा तद् अस्मत्पार्श्वे खेदितवन्तः तद् मुद्रितं नास्ति तत् परं तस्यापि मुद्रणं भविष्यति अष्टाध्याय्याः अपि तत्र कुत्रचित् विधचरणैः तत्र महाभाष्ये यद् उक्तं तन्नोचितम् इति निर्णीतम् कुतश्चित् पतञ्जलिमुनिना पाणिनेः खण्डनं कृतं तन्न साधु इति निर्णीतम् कुत्रचित् कात्यायनमुनेः खण्डनम् अयुक्तम् इति निर्णीतं तत् सप्रमाणं परिश्रम वेदस्य अत्यन्तमेव कृतं व्याकरणे यथा पाणिनिन शालीन कौपीने अधृष्टा कार्ययोः इति उक्तं शालीन शब्दस्य अधृष्टा इति अर्थः कृतः किन्तु धर्मशास्त्रे तत्र धर्मसूत्रादौ शालीनः गृहस्थः भवति शालीनगृहस्थस्य विशिष्टा परिभाषा वर्तते साधु अत्र न आगता शालीनः इति अधृष्टः इति ज्ञातं तत्र शास्त्रानुसारम् एतद् भवितव्यम् इति तत्र वार्तिकं निर्मितम् साला परिसरा नतिक्रमणे नैव सर्वकार्याणां साधने समर्थे गृहस्थे च शालीन इतिष्यते तत् पितृतरणे निर्मितं वार्तिकं निर्मितं तदर्थम् एवम् अन्य बहुषु स्थले सन्ति बहुषु स्थले शास्त्राणां वेद वेदाङ्गादि शास्त्राधारेण यत् किमपि तत्र कृतं शास्त्राधारेण प्रमाणाधारेण कृतं न स्वमनीषया यदि तद् अभ्यस्यते तर्हि व्याकरणे अपि प्रावीण्यं भवति तत् इदानीं प्रकाशितं नास्ति यदि सवार्तिकः अष्टाध्यायी पाठः स अस्मत्पितृचरणसम्पादितः प्रकाश्यते तर्हि तत्र विद्यार्थिनां कृते अतीव उपयोगी भविष्यति एवञ्च भवत् पितृचरणैः केरलराज्यमपि कृत्वा सोमयागौ दृष्टः इति श्रूयते तत्र किं कारणं कीदृशः अनुभवः तत्र ते प्रथमं वेदान्तस्य अद्वैतवेदान्तस्य विद्यार्थिनः आसन् तत्र शालायामपि तस्यैव अध्यापकत्वेन ते नियुक्ताः अध्यापयन्ति स्म किन्तु वेदान्तस्य पूर्वं वेदस्य कर्मकाण्डभागः वर्तते इति तत्र वेदवेदाङ्गाध्ययने यदि ते संलग्नः तदा तैः अनुभूतं तथा च तयोः सम्बन्धः कः कर्मकाण्डभागस्य ज्ञानकाण्डभागस्य अथ च मीमांसाशास्त्रे अपि पूर्वं कर्मकाण्डस्य विवेचना दैमिनीयधर्ममीमांसायाम् अनन्तरं बादरायणीयब्रह्ममीमांसायां ज्ञानकाण्डस्य मीमांसा वर्तते तर्हि अनयोः सम्बन्धः कः इति तेषां जिज्ञासा आसीत् तस्मिन्नेव विषये ते विद्यावारिधिं कर्तुं प्रवृत्ताः आसन् तस्मिन् समये वैदिकयज्ञः औपनिषदम् आत्मज्ञानञ्च यज्ञैः वैदिकयज्ञैः आत्मज्ञानाय सहयोगः भवति यज्ञानुष्ठानेन चित्तशुद्ध्या भवति इति तु सर्वे कथयन्ति किन्तु प्रयोगात्मकरूपेण तत्र यज्ञे अपि तत्र प्रजापतेः प्रतिमा यज्ञः प्रजापतेः प्रतिमा वर्तते इत्यादि वेदेषु वर्तते इदं कर्म एतदर्थम् इत्यादि ब्राह्मणग्रन्थेषु बहुशः तत्र आत्मज्ञानसम्बद्धता वर्तते तदर्थं तैः तस्मिन्नेव समये केरलेषु वैदिके सोमयागः भवति इति श्रुत्वा ते तत्र गतः सुखपुरं ग्रामे पय्याड् ग्रामे च बहुभिः विद्वद्भिः वैदिकैः तैः तेषां संलापः जातः तत्र सम्पूर्णस्य सम्पूर्णं यजुर्वेदं कण्ठस्थं कृतवन्तः मुट्टुत्तिरिपल्लि कट्टिल्ल मामण्ण इट्टिरवि इति महान्तः वैदिकः आसन् तैः सह अपि ते मिलितवन्तः सोमयागमपि दृष्टवन्तः तदनन्तरं तैः एकः श्लोकः रचितः
साध्यात्मै साधि दैवैर् दुर्भगमतरै साधि भूतैस्तथैव भव्यै सामाजिकैश्चाप्यतिमहित गुणैः राष्ट्रियैश्चापि पक्षैः युक्तानां मन्द शिक्षा सुविदित महसां श्रौतयज्ञ क्रियाणां निर्वोढारोद्विजेन्द्रा असुकर तपसः केरलस्था जयन्ति इति इत्थं ते वैदिकयज्ञस्य औपनिषदात्मज्ञानस्य च तत्र समन्वयं तत्र प्रदर्शितवन्तः स्वकीय अनुसन्धान अन्ततः सः वेदान्ती नाम अद्वैतवेदान्ती आसीत् आम् तत्र वेदान्तग्रन्थेऽपि पितृचरणैः ब्रह्ममीमांसासूत्रभाष्यं कृतं प्रकाशितं च वाराणसीतः तत्रापि तत्र किं नाम ब्रह्ममीमांसासूत्रम् इति बादरायणसूत्रम् शारीरकम् शारीरकम् इति यद् उच्यते तत्रापि भाष्यं कृतं तदापि अधुना वेदान्तेषु प्रचरति ततश्च छन्दःशास्त्रम् एकम् अवशिष्टम् तत्रापि बहु परिश्रमं कृतं पितृचरणैः तत्र छन्दस्य वृत्तस्य च को भेदः जनाः वृत्त इति छन्द इति पर्यायत्वेन अपि प्रयुङ्क्ते तत्र वृत्तं नाम किं छन्दं नाम किम् इति पूर्वमेव नैपालीयभाषायां वृत्तनक्षत्रमाला इति लघुग्रन्थस्य रचना कृता पिङ्गलच्छन्दसूत्रमपि व्याख्यातुं भवताम् इच्छा आसीत् तन् न अपार्यत व्याख्या न जाता तस्य व्याख्या न जाता परं छन्दशास्त्रेऽपि सम्यक् अधीत्वा तस्य ज्ञानं तु भवतः आसीत् तत्र छन्दो वृत्तशब्दयोः व्यत्यासः कः कल्पितः छन्द एतस्मिन् छन्दसि एतावन्ति अक्षराणि भवन्ति इति नियमः तत्र गुरुलघुनियमः नास्ति छन्दसि तत्रैव यदि समानेषु अक्षरेषु गुरुलघुनियमभेदेन बहूनि वृत्तानि भवन्ति एकस्मिन् एव छन्दसि तदन्तर्गतानि वृत्तानि बहूनि भवन्ति तत्र इन्द्रवज्रा वृत्तम् उपजाति वृत्तं वंशस्थं वृत्तं किन्तु छन्दः तु गायत्री छन्दः त्रिष्टुप् छन्दः जगति छन्दः तदन् एकस्मिन् छन्दसि अनेकानि वृत्तानि भवितुं शक्नुवन्ति गुरुलघुभेदे किन्तु अक्षराणां संख्यया छन्दः एकं भवति कल्पशास्त्रविषये अपि अहं किञ्चित् वदामि तत्र कल्पशास्त्रस्य लोके प्रयोगस्य विषये तत्र संस्कारा कर्मणां च विधयः उपलभ्यन्ते अत्र शुक्लवेदिने अपि कृते उपलभ्यन्ते परं तत्र गृह्यसूत्रस्य मिश्रितत्वम् अपि दृश्यते लौकिकविधिषु ये प्रसरन्ति तेषु अशुद्धयः बहवः सन्ति इति बहुशः परिशीलितं तिरुतरणैः संस्कारपद्धतिश्च रचिता विवाहपद्धतिश्च रचिता संस्कारपद्धते प्रकाशनं प्रायेण पञ्चवर्षपूर्वं जातं प्रयाणस्य पितृतराणां प्रयाणस्य अनन्तरम् अधुना च विवाहपद्धतेश्च अस्माभिः प्रकाशनमपि सर्वविधत्वेन गृह्यसूत्रानुकूलविवाहपद्धतेः अपि प्रकाशनं कृतम् पूर्वमेव सन्ध्योपासनपद्धतिः भारतदेशादपि तत्र हिन्दीभाषा भूमिकया सहिता ब्रह्मयज्ञपद्धतिरपि वाराणसे नेपालदेशाच्च उभयतः प्रकाशिता तत्र यत्किञ्चित् अत्र लोके किं तत्र अन्त्यकर्मपद्धतिः अपि प्रकाशिता अत्र लोके भ्रमः अस्ति यत् अन्त्यकर्म तत्र बहु धनसाध्यत्वम् अस्ति अन्त्यकर्मणः इति तन्नास्ति यदि ब्राह्मणः तत्र स्वगृह्यसूत्रानुसारम् अन्तपद्धतिं कुर्वन्ति तत् बहु धनसाध्यं न सुखेनैव कर्तुं शक्यते इत्यपि तत्र उद्घोष्टं तत् सह्यादानादिकं तस्य अनिवार्यत्वं नास्ति इत्यादि सर्वं निर्णीतम् इति कृत्वा तस्यापि महत्त्वम् अत्यन्तं वर्तते तत्र सन्ध्योपासनं
स्वशाखा गृहसूत्र विधि नैव कर्तव्यम् अथवा गृहसूत्रे विधि नास्ति तर्हि परिशिष्ट स्वशाखा परिशिष्ट सूत्रानुसारमेव सन्दोपासनं कर्तव्यम् अन्य शाखा अनुसारं वा लौकिक पद्धत्यनुसारं वा न कार्यं ब्राह्मणे स्वशाखा गृहयुक्त विधि नैव कार्यमिति तत्र तत्रापि विस्तृता भूमिका वर्तते तत्र प्रमाणानि अपि दत्तानि सन्ति बहुभिः विद्वद्भिः तस्य प्रशंसा कृता वर्तते तैः मध्यन्दिनीय वायुसेने शुक्लयजुर्वेद शाखाध्यायी गृहसूत्रानुकूला एकोद्दिष्ट श्राद्ध पद्धतिश्च प्रकाशिता तदपि वयं तस्य हिंदी भूमिका रक्षित्वा वाराणसीतः अपि प्रकाशनं कर्तुम् इच्छामः तस्य अपि योजना तैः अष्टादश पुराणानि सम्पूर्णानि अधीतानि केवलं न अधीतानि तेभ्यः प्रमाणानि सङ्कलितानि श्लोकाः सङ्कलिताः यैः स्वशाखाविधीनां पुष्टिः भवति स्वशाखा विधि नैव एतत् कर्तव्यम् इति पुराणेषु बहुशः उल्लिखितम् अस्ति किन्तु पौराणविधिः तु पृथक् प्रयोजनार्थं वर्तते पुराणेषु अपि स्वशाखाविधिः एव अनुसर्तव्यः इति लभ्यते तानि वचनानि तैः सङ्कलय्य सन्ध्योपासनसम्बद्धानि चेत् सन्ध्योपासनभूमिकायाम् अन्य कर्मकाण्डसम्बद्धानि चेत् तद्भूमिकायाम् अथवा ज्योतिषसम्बद्धानि चेत् वेदाङ्गज्योतिषभूमिकायां तत्र उल्लिखितानि उट्टङ्कितानि अष्टादशपुराणवचनानि अपि अत्र उल्लिखितानि एव सन्ति वेद तत्र ज्ञानार्थं तत्र वेदाध्ययनं ऋग्वेद अथर्ववेद सामवेद इत्यादि सर्व लौकिकरूप सर्वेषां वेदानां लौकिकरूपेण स्वाध्ययनं भाष्यपूर्वकम् आश्चर्यं तदपि कृतम् तेषां वचनानि अपि तत्तत् सङ्कलितानि तत्तत् प्रयोजनाय तत्तत् ग्रन्थेषु सङ्कलितानि अपि न केवलं संहिताभागः परं ब्रह्मणग्रन्थानि च आश्चर्यम् इत्थं तैः साङ्गवेदाध्ययनस्य तदनन्तरं षट्सु वेदाङ्गेषु एव ग्रन्थरचनस्य च कार्यं विहितं वर्तते एवं मीमांसा न्यायविस्तरेपि किमपि कृतं अध्ययनं कृतम् आवश्यकप्रमाणानि तत्तत् ग्रन्थेषु तु रक्षितानि किन्तु मीमांसाग्रन्थस्यैव व्याख्यानादिकं न कृतं योजना तु कृता परं समयो न अभवत् तस्य कृते एतद् विहाय गुरुमुखेन वेदाध्ययनं वेदाङ्गाध्ययनमपि कृतम् इति भवतु एवम् एवम् तत्र पूर्वं तु लौकिकरूपेण वेदाध्ययनं कृतं पितृचरणे वेदान्तस्य अध्यापनमपि प्रारब्धं लौकिकरूपेण अध्ययनं कृत्वा अध्यापनमपि प्रारब्धं परं च यदा ते चत्वारिंशत् वर्षदेशीयाः आसन् तदा सर्वं पठित्वा शास्त्रं पठित्वा गुरुमुखाध्ययनं तु विस्मृतप्रायं कुले नास्ति अस्माकं एतत्तु मया तु अहं जानामि तर्हि तु अवश्यमेव कर्तव्यम् इति कृत्वा तत्र भवता निश्चितम् एतत् मया अवश्यं कर्तव्यम् इति तत्र गुरवः अपि प्राप्ताः तेन कारणेन चत्वारिंशत् संहिताभागः ब्राह्मणभागः तथा श्रौतसूत्रं गृह्यसूत्रं भौतृकपरिशिष्टं सुल्बसूत्रं तत्र त्रिशकण्डिकस्नानसूत्रं श्राद्धसूत्रम् एतत् च गुरुचरणस्य मुखाद् प्रातः गत्वा भोजनादिकं किमपि अकृत्वैव नियमानुसारं ते कृतवन्तः तदनन्तरं वयमपि पाठितः साधु साधु नाम सूत्रगतानां मन्त्राणां गुरुमुखात् प्राप्तिस्य आवश्यकं तत्रापि सूत्रेषु अपि मन्त्राः सन्ति तेषामपि गुरुमुखादेव अध्ययनम् आवश्यकम् इति अत्र शास्त्रानुसारं निष्कर्षः स एव इति कृत्वा तेषां वाणी कीदृशी आसीत् यथा भवन्तौ तत्र वाणी तत्र यूट्यूब् मध्ये उपलभ्यते सुदर्शन महोदय इतः तत्र काष्ठवर्णमण्डपनगरं प्राप्य
गृहम् अन्विष्य गृहे एव गत्वा तर्हि तत्र संरक्षितं वर्तते। सामाजिकरूपेण परिचितः आसीत् सुदर्शन महोदय पूर्वं, तेनैव कारणेन अहं तत्र गृहे आगन्तुम् इच्छामि, मिलितुम् इच्छामि इति वदत्। तत्र गत्वा तत्र दृश्यचित्राणि अपि तत्र अप्रसारितानि कानिचन वचनानि तु अस्माकं पार्श्वे अपि सन्ति, किन्तु प्रसारणं सुदर्शन महोदयेन कृतमस्ति। साधु एवञ्च तादृश महतः जनस्य सन्ततिः युवाम् एवञ्च अन्येपि इतोपि त्रयः पुत्राः सन्ति, ते भवतोः अपि च भवताम् अस्मिन् पथि पितृचरणेभ्यः प्रेरणा महती स्यात् केवलम् उदाहरणमात्रेण। तद्विहाय अन्ये के प्रयासाः विहिताः युष्माकं शिक्षणे संस्कारे च? विशेषतः पितृचरणानां धारण्यं यत् प्रचलिता शिक्षापद्धतिः ब्राह्मणानुकूला नास्ति, विशेषतः शैशवे तु अवश्यं रक्षितव्यः एते इति। ते विश्वविद्यालये पाठयन्तः आसन्, अन्ये वदन्ति स्म कथम् इत्थं कुर्वन्ति, आधुनिका नगरे स्थित्वा अपि गृहे एव रक्षन्ति स्वान् बालान् इति वदन्ति स्म। तेषां दारढ्यं तु कल्पनाया अपि परम्, अथ न कर्तव्यं संस्कृते वक्तव्यं, केवलं संस्कृतमेव पठितव्यं बालैः, पश्चात् मेधावृद्धिः भवति तदा गणितं विज्ञानं यत्किञ्चिदपि पठितुं शक्यते इति दृढम्। परिसरे अन्येभ्यः जनेभ्यः टीकाः लब्धाः एवं न कार्यम् इति, एवं बहुशः लब्धा गृहे गृहे सम्बन्धिभ्यः अपि गृहे आनुकूल्यं, गृहे तु तत्र अस्माकं परम्परया एव गृहे ज्येष्ठः यद्वदति तदेव चलति, तदेव बह्या जनाः तु यत्किमपि वक्तुं शक्नुवन्ति ते वदन्ति स्म, कदाचित् पीडा अपि भवति स्म। वयं तु कस्मिन् विद्यालये पठसि, कति कक्षायां पठसि इति कुटुम्बजनाः आगत्य पृच्छन्ति स्म, तथा वयं तु स्वाध्यायशालायां पठामः, गणितं पठसि किम्, आङ्ग्लभाषां न तादृश आङ्ग्लभाषादिकं किमपि न पठ्यते इति कदाचित् मनसि भवति न सङ्कोच भवति स्म। परं वयं तु पितृचरणः अत्यधिकं पठिता इति सर्वं जानन्ति इति विश्वासः आसीत् बालानामपि। ते आधुनिक पाश्चात्य प्रणाल्या अपि पठितवन्तः आसन् किञ्चित् विज्ञानादिकमपि, गणितं तेन कारणेन अपि तत्र निश्चयः मार्गः साधु। भवन्तः पञ्चभ्रातरः, पञ्च युष्माकं पाठने अधिकसमयः अपेक्षितः स्यात्, स तु एकः एव वृत्त्यर्थम् अपि गच्छति, एवं तथापि एवं तत्र श्रुत्वा अहम् एकं श्लोकं श्रावयामि। अहं कदापि पुस्तकेन न पठितवान् तत् प्रारम्भ, एतत् सर्वं श्रुत्वा एव। ब्राह्मणस्य द्वयो धर्मस्तन्ते वक्ष्यामि केवलं, तममेव महाराज धर्ममाहुः पुरातनम्, स्वाध्यायाभ्यसनं चैव तत्र कर्म समाप्यते, अकुर्वाणं विकर्माणि शान्तं प्रज्ञानतर्पितं, कुर्वीतापत्यसन्तानमथो दद्यजेथ चैव। तत्र ब्राह्मणस्य महत्त्वं महाभारते ते च स्वकीयां प्रणालीमित्थं वदन्ति स्म। दोषावस्तर हि प्रयुक्तैश्च मौखैः ह्रस्वैर्वाक्यैर्बालभावानुकूलैः दैव्यं भारत्यन्न येषु अनुसृतानि, सैषा वाणी तातभाषास्ति चैषम्, पाश्चात्यानां कूटनीत्या प्रवृत्तं मिथ्या शिक्षां भौतिकत्वैकनिष्ठां, तन्मूलं च धर्मतां दासतां च विप्रादीनां माष्टुमेष प्रयत्नः, पश्चाद्व्याख्यां मुख्यतो वेदनिष्ठां सम्यक् कृत्वा पाणिनीयागमस्य, पुंसः पुत्रांस्तं हि सम्पाठ्य यत्नात् प्रौढीकर्तुं व्याकृतौ कामये च
इत्यादि रूपेण स्वकीयं पद्धतिं श्लोकेन ते रचितवन्तः इत्थमित्थं मया कर्तुम् इष्टम् पाठनपद्धति अवश्यं द्रष्टव्या इयं पद्धतिः एवञ्च तत्र अत्र प्रथमभागस्य प्रथमश्लोकस्य द्वितीयश्लोकस्य तु अर्थस्पष्टः प्रथमश्लोके किम् उक्तं दोषावस्था इति तद् वैदिक अतीव वेदे श्रद्धा आसीत् दोषा इति रात्रिः तत्र अहोरात्रं ह्रस्वै वाक्यै बालभावानुकूले अहं व्यहरामि तेनैव शिक्षणं भवति तथैव युष्माकं शिक्षणं प्रारम्भे प्रारम्भे अहम् अष्टवर्गपर्यन्तं किमपि पठितुं न पारयामि स्म अग्रजा एव त्वम् अधुना तु अष्टवर्षीयः अथ लिपिम् अहं शिक्षयामि इति कृत्वा तत्र श्रुत्वेन श्रुत्वा पठन्ति स्म श्लोकान् पठन्तु इति न स्वयं पठन्ति स्म वयं श्रुत्वा ओहो एतदस्ति इति कतिपयदिनेभ्यः तदागच्छति बालानां कृते तदेव साधु तत् लिपिशिक्षणादिकं सर्वमपि तत् असाधु बालानां कृते तत् कृत्रिमम् अत्र लिपिशिक्षणं कृत्रिमम् तत्र अहम् अधुना शिक्षाया विषये अपि कार्यक्रमेषु गत्वा वदामि केचन माम् आह्वयन् तत्र आह्वानं कुर्वन्ति सिसवः श्रुत्वैव शिक्षन्ति दृष्ट्वैव शिक्षन्ति तत् आधुनिकाः अपि वदन्ति परम् अधुना कुचालितया शिक्षया कुशिक्षया बालानाम् अधिकारस्य सर्वथा हननम् जायमानमस्ति ते तु केवलम् खेलितुमेव समर्था पञ्चवर्षीया चतुर्वर्षीया विद्यालये स्थापयित्वा पुस्तकं पठ इदं लिख तत्तु सर्वथा अनुचितम् इति मया पुनः पुनः पितुः संस्कारेणैव मम अहं चिकित्सा विद्यालये पाठयामि तान् वदामि भवन्तः पञ्चदश वर्षपर्यन्तं कुशिक्षया शिक्षितः अथ तथा मा भवतु यदि पठितुम् इच्छा अस्ति तत्र रुचिः अस्ति तर्हि साधु न तर्हि यत्किमपि कुरुध्वम् परं लोकवञ्चनं मा कुरुत यदि एवं तत् भवदनुभवस्य आधारेण भवन्तौ अपि स्वपुत्रेभ्यः तयैव विधि तेनैव विधिना पाठनं कुर्वन्ति एवम् एवं तस्य प्रयासः क्रियमाणः तत्र पञ्चवर्षपूर्वं लिपिशिक्षणादिकं किमपि न कर्तव्यम् इति अस्माभिः अपि न कृतं वयं मम पुत्री तत्र ट्विटर् मध्ये अस्ति एतत्तालतम एतादृशं श्लोकम् एतत्तालतमालसालसरलब्ध्यालूलवल्ली लता छन् सूर्यकरप्रतापरहितं सङ्ख्यन्दुकुन्दोज्ज्वलम् एतत्तालतमालसालसरलब्ध्यालूलवल्ली लता छन् सूर्यकरप्रतापरहितं सङ्ख्यन्दुकुन्दोज्ज्वलं गन्धर्वामरसिद्धकिन्नरवधुस्तुङ्गस्तनाश्वालितं स्नानाय प्रतिवासरं भवति मे गाङ्गं जलं निर्मलम् इति त्रिवर्षीया वदति तथा श्रुत्वैव भवति श्रुतिशिक्षणं सर्वथा साधु इति अस्मन् मतं बालेभ्यः तत्र श्रुतिशिक्षणार्थं भवन् माता सहकरोत् माता अपि संस्कृते यदा वयं बालाः तदा पितृभाषा तु संस्कृतमेव यदि वयं तत्र किञ्चित् कारणेन नैपालीयभाषायां वदामस्तदापि पितृचरणा संस्कृते एव उत्तरं ददति स्म तथा माता अपि श्रुत्वा तत्र व्यावहारिकं संस्कृतं वदति सा न पठितवती केवलम् अक्षराणि नेपाली अक्षराणि एव जानाति परं व्यावहारिकं संस्कृतं तु सापि जानाति एवञ्च श्लोकानां भवत् पुत्रेभ्यः श्रावणार्थम् एवं तयापि प्रयासः कृतो वा अथवा मात्रापि एवम् एवं सापि जानाति सापि नैपालीयभाषायां श्लोकान् अपि रचयति श्रुत्वा छन्दसज्ञानेन अनेन स्मरितोऽस्मि भवत्पिता एकं
पद्यम अथवा पद्यानि बहुनि रचितवान् इति श्रावितम्। कविः अपि आसीत् परं तत्र दृष्टिः नासीत्, काव्यस्य करणे रुचिः नासीत्, रुचिर्नासीत्। शास्त्रीय विषये एव रुचिः, कदाचित् श्लोकेषु अपि तत्र स्थापयति एवं। तत्र कौण्डिन्येन शिक्षा अपि श्लोकबद्धा एव, श्लोकबद्धा सम्पूर्णतः श्लोकबद्धा। स्वव्याख्यानमपि तत्रैव गद्यरूपं, व्याख्यानमपि स्वकृतमेव व्याख्यानं। मुख्य शिक्षा तु श्लोकरूपा एव। तर्हि महान् जनः भवत् पितृचरणा एव पिता, तत्र तस्य प्रतिभामात्रेण अपि च परिश्रमेण बहुषु वेदाङ्गेषु तेन नूतनम् आविष्कृतम् अथवा जीर्णोद्धारः कृतः। तस्य प्रचारार्थं भवद्भिः कीदृशाः प्रयासाः विधीयमानाः? एवम्, अत्र अस्माभिः अत्र आगमनमपि तस्यैव अंशः, तत्र विशेषतः जो वेदाङ्गज्योतिषस्य व्याजेन वयम् अत्र आगतः। परम् अत्र मुत्तूरु गमनं, तत्र वेदविधिभिः मेलनम् इत्यादिकं, तस्य वयमपि किञ्चित् शिक्षितुं वाञ्छामः। तत्र तत्र पितृचरणस्य कार्याणां परिचयोऽपि भवेत् इत्येव कारणं। तत्र अस्माभिः पूर्वं मया उक्तं, पितृचरणैः लिखितमस्ति, हस्तेन लिखित्वा सम्पाद्य रक्षितं, तस्य शनैः शनैः प्रकाशनं, किञ्चित् मासपूर्वद्वयपूर्वमेव विवाहपद्धतिः प्रकाशिता एवं, तत्र पूर्वं संस्कारपद्धतिः इति, तद् अनन्तरं भविष्यति, अथ न जाने अष्टाध्यायी अपि प्रकाशयिष्यते, संशोधिता सम्पादिता अष्टाध्यायी प्रकाशयिष्यते। मनुस्मृतेः वैदिकप्रिया नाम्नी व्याख्या लिखिता अस्ति, सम्पूर्णस्य मनुस्मृतेः स्वीया वैदिकप्रिया इति, तत्र अन्वर्थ नाम्नी व्याख्या। तत्र अस्माकम् एषः अपि प्रयासः वर्तते, एषु वेदविद्यालयेषु साङ्गवेदाध्ययनं कर्तव्यमिति अस्ति। तत्र षण्णामेव वेदाङ्गानाम् अनया रीत्या पाठनं प्रचलति इति अस्माकं धारणा वर्तते। प्रायः किं वर्तते, वेदस्य कर्मकाण्डस्य च ज्ञानं तत्र दातुं वाञ्छन्ति वेदविद्यालयेषु, तत्र विद्यार्थिनः अपि तदेव ग्रहीतुं वाञ्छन्ति। तत्र प्रायः अस्माभिः उच्यते स्वशाखा गृह्यसूत्रपरिशिष्टसूत्रमपि तत्र पठितव्यं, तदनुसारं तस्मार्थकर्मकाण्डस्य अनुष्ठानं कार्यम् इति एतावदेव तत्र भवति। यत्र वेदाङ्गसहितस्य वेदस्य अध्यापनं भवति, तत्र शिक्षायाः अपि इत्थम् अध्यापनं कर्तुं शक्यते। कल्पसूत्राणां तु भवत्येव, तद् व्याकरणस्य यदि अस्मत्पितृचरणैः सम्पादितस्य सवार्तिकस्य प्राचीनवार्तिकैः नूतनवार्तिकैश्च सहितस्य यदि तत्र अध्यापनं प्रचलेत्, तर्हि तत्र ज्ञानं विद्यार्थिनां व्याकरणज्ञानं शास्त्रज्ञानं वर्धते। तस्मात् एतद् उचितम् इति तैः संलापः अस्माकं कर्तुम् इष्टः। एवं निरुक्तस्था ग्रन्थे यदि शक्यते तर्हि सर्वः अपि वेदभाषानि घण्टुः, न तर्हि ब्रह्मवर्गः, तस्य अवश्यं तत्र अध्यापनीयः। एवञ्च ज्योतिषे लगधमुनिप्रोक्तस्य वेदाङ्गज्योतिषस्य अर्थसहितम् अध्यापनं भवन्तं तः चालयितुम् इच्छन्ति तर्हि अस्माकं सहयोगः भविष्यति इति। अनेन प्रकारेण साङ्ग वेदाध्यापने अस्माभिः तत्र प्रयासः कृतः वर्तते। तैः यः अनुभवः कृतः अथवा तेषां यः विचारः वर्तते, ते अपि विचारः अपि वयं शृणुमः। तथा च लौकिकानां जनानां कृते संस्कृतभाषा शिक्षणार्थमपि तत्र अग्रजैरेव पितृचरण मार्गनिर्देशनानुकूलं, तत्र व्यावहारिकं संस्कृतम् इति, तत्र बालपुस्तकं प्रथमं द्वितीयं तृतीयं च प्रकाशितमस्ति। एतदपि तत्र जिज्ञासा वर्धनार्थम्, एतच्च नेपालीयभाषायां धर्मसंस्कृतिशिक्षा इति बालानां कृते धर्मसंस्कृतिशिक्षा स्थानीयया अस्मद्भाषया।
संस्कृत श्लोकः अपि सन्ति हन्ति वैदिक मंत्र संग्रह इति पूर्वं तत्र कल्पशास्त्रस्य ये भी मंत्र गृह सूत्रे आगच्छन्ति श्रौत सूत्रे आगच्छन्ति संस्कार श्राद्धादिक कर्मसु आवश्यकानि यदि सर्वमपि पठितुं न शक्यते तर्हि तेषां तु गुरुमुखात् अध्ययनं कर्तव्यम् इति मनीषया वैदिक मंत्र संग्रह माध्यन्दनीय वासने शुक्ल यजुर्वेद शाखाध्याय निरग्निक द्विज सदाचार कर्म संस्कार कर्म श्राद्ध कर्म आदि वैदिक मंत्र संग्रह सपरिशिष्ट इति तत्तु पूर्वमेव प्रकाशित एतद् यदि कश्चन ब्राह्मण कुलजः जनः सम्पूर्णं वेदं ब्राह्मण ग्रन्थं श्रौतं गृहं च पठितुं समर्थः नास्ति तर्हि अपि स्वानुष्ठान निर्वाहाय एतावत् अधीयते तर्हि स्वार्थम् अनुष्ठानं प्रचलति श्रौतस्य कृते तु आवश्यकम् इति एतत्तु सर्वैः कर्तव्यं प्रायः एतत्तु सर्वैः कर्तव्यम् इति एतत् प्रकाशितं वर्तते अन्यशाखा अध्यायिनापि इत्थमेव मन्त्रसङ्ग्रहं निर्वीय तस्य अध्यापनं चालयित्वा बहूनां ब्राह्मण तत्र स्वार्थानुष्ठानं सुलभं कुर्युः इति इच्छा श्रौतस्य कृते तु सम्पूर्ण वेदाध्ययनम् आवश्यकमेव स्मार्थाध्ययनं तु सर्वेषाम् अनिवार्यं स्मार्थानुष्ठानं तदर्थं तु एतादृशरीत्या मन्त्रसङ्ग्रहस्य एव अध्ययनमपि प्रचालनीयम् इति दृष्ट्या एकाग्निकाण्डः इति वर्तते तत्र एतादृशमेव गृह्यकर्मणां मन्त्राणां सङ्ग्रहः तत्तु सर्वैः अध्येतव्यं तथा तदनुसारमेव अनुष्ठानं कर्तव्यं यत्किञ्चित् वर्तते तद् न स्वशाखानुरूपमेव कर्तव्यं सर्वम् अनुष्ठानम् इति उपदेशः एवञ्च सः महान् मेधावी आसीत् गृहेपि तस्य आनुकूल्यम् अवर्तत तस्य इच्छानुसारेण अध्ययनं प्रौढे वयसि अपि अनुवर्तयितुम् अध्यापयितुं च तस्य अन्यैः सह व्यवहारे कीदृशी गतिरासीत् सः एकः श्लोकः स्मर्यते अधुना भवतः प्रश्नेन नारिकेलसमाकारः दृश्यन्ते हि सुहृज्जनः अन्ये बदरिकाकारः बहिरेव मनोहरः इति केचन जनः तत्र रुक्षवाक्यं प्रयुञ्जन्ते इति वदन्ति स्म परं तथा पितृचरणः तु वदन्ति स्म यत् तत्र व्यवहारः कथं कर्तव्यः तेन पश्चात् किं भवति इति विचार्यैव कर्तव्यम् अत्र लालनं लालयेत् पञ्चवर्षाणि दशवर्षाणि ताडयेत् प्राप्ते तु षोडशे वर्षे पुत्रं मित्रवदाचरेत् इति नीतिशास्त्रोक्तमपि तेन कारणेन दृढः स तत्र नियमादिषु दृढः तत्र वाक्येपि दृढः तादृशः किञ्चित् रुक्षः किञ्चित् किञ्चित् तत्र वयं यदा रुग्णः तदा तु बहु मृदुः अस्तु धन्योऽस्मि न केवलं ज्योतिर्विषयस्य परिचयार्थम् अपि तु भवत्पितृचरणानाम् अन्येषु शास्त्रेषु अपि परिचयः कारितः तेन किं कीदृशः पुनरुद्धारः कृतः प्रयासः क्रियमाणः भवद्भ्याम् अपि च भवत् सर्वस्मादपि प्रायेण मुख्यं भवतां शिक्षणम् अपि च भवत्पितृचरणस्य दृढिमा शिक्षणस्य विषये अस्माकमपि स्फूर्तिदायिका एतादृशम् अवसरं वयं दृष्ट्या प्राप्तवन्तः अतः संस्कृतभारती अपि एतत् सन्दर्शनं कर्तुम् अपि च सुदर्शनः विशिष्य प्रेरितवान् अतः तेभ्योपि मम सादरं धन्यवादाः संस्कृतभारती सुदर्शनमहोदयापि अत्र सर्वान् अपि अहमपि धन्यवादाः इत्येव वदामि संस्कृतभाषा प्रसरतु तथा च वेदानां वेदाङ्गानां च अध्ययनं प्रसरतु इति कामयमानः सर्वे साधुवादान् वितरामि नमो धर्माय महते वेदाय च स्वयम्भुवे ऋषिभ्यश्च ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः